ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता षष्ठोऽध्यायः षष्ठोऽध्यायः आत्मसंयमयोगः आत्मसंयमयोगः। श्रीभगवानुवाच श्रीभगवानुवाच तपस्विभ्योऽधिको योगी तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः ज्ञानिभ्योऽपि मतोऽधिकः। कर्मिभ्यश्चाधिको योगी कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन तस्माद्योगी भवार्जुन। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः। कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषाम् योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना मद्गतेनान्तरात्मना श्रद्धावान् भजते यो माम् श्रद्धावान् भजते यो माम् समे युक्ततमो मतः समे युक्ततमो मतः। योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना श्रद्धावान् भजते यो माम् समे युक्ततमो मतः श्रद्धावान् भजते यो माम् समे युक्ततमो मतः। योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना श्रद्धावान् भजते यो माम् समे युक्ततमो मतः योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना श्रद्धावान् भजते यो माम् समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरिः ॐ तत्सत् हरिः ॐ तत्सत् ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता सप्तमोऽध्यायः सप्तमोऽध्यायः ज्ञानविज्ञानयोगः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच श्रीभगवानुवाच मय्यासक्तमनाः पार्थ
मय्यासक्तमनाः पार्थ योगैयुञ्जन्मदाश्रयः योगैयुञ्जन्मदाश्रयः असंशयं समग्रं माम् असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु यथा ज्ञास्यसि तच्छृणु मय्यासक्तमनाः पार्थ योगैयुञ्जन्मदाश्रयः मय्यासक्तमनाः पार्थ योगैयुञ्जन्मदाश्रयः असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु मय्यासक्तमनाः पार्थ योगैयुञ्जन्मदाश्रयः असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु मय्यासक्तमनाः पार्थ योगैयुञ्जन्मदाश्रयः असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु ज्ञानन्तेऽहं सविज्ञानम् ज्ञानन्तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते ज्ञातव्यमवशिष्यते ज्ञानन्तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः ज्ञानन्तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते ज्ञानन्तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते ज्ञानन्तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु मनुष्याणां सहस्रेषु कश्चिद्यततिसिद्धये कश्चिद्यतति सिद्धये यततामपि सिद्धानां यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः कश्चिन्मां वेत्ति तत्त्वतः मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः हरिः ॐ तत्सत् हरिः ॐ तत्सत्